श्रीमङ्गलचण्डिका स्तोत्रम्। ॐ ह्रीं श्रीं क्लीं सर्वपूज्ये देवी मङ्गलचण्डिके। ऐं क्रूं फट् स्वाहेत्येवं चाप्येकविंशाक्षरो मनुः। पूज्यः कल्पतरुश्चैव भक्तानां सर्वकामदः। दशलक्षजपेनैव मन्त्रसिद्धिर्भवेन्नराम्। मन्त्रसिद्धिर्भवेद् यस्य स विष्णु सर्वकामदः। ध्यानं च श्रूयतां ब्रह्मन् वेदोक्तं सर्वसम्मतं। देवीं षोडशवर्षीयां रम्यां सुस्थिरयौवनां। सर्वरूपगुणाढ्यां च कोमलाङ्गीं मनोहराम्। श्वेतचम्पकवर्णाभां चन्द्रकोटिसमप्रभां। वह्निशुद्धां शुकाधानां रत्नभूषणभूषितां। बिभ्रतीं कबरीभारं मल्लिकामाल्यभूषितं। बिम्बोष्टिसुदतीं शुद्धां शरत्पद्मनिभाननाम्। ईषद्धास्य प्रसन्नास्यां सुनीलोल्पललोचनां। जगद्धात्रीं च दात्रीं च सर्वेभ्य सर्वसम्पदां। संसारसागरे घोरे पीतरूपां वरां भजे। देव्याश्च ध्यानमित्येवं स्तवन् श्रूयतां मुने। प्रयतः सङ्कटग्रस्तो येन तुष्टावशङ्करा। रक्ष रक्ष जगन्मातर्देवी मङ्गलचण्डिके। संहर्त्री विपदां राशेर्हर्ष मङ्गलकारिके। हर्षमङ्गल दक्षे च हर्षमङ्गलचण्डिके। शुभे मङ्गल धूपक्षे च शुभमङ्गलचण्डिके। मङ्गले मङ्गलार्हे च सर्वमङ्गलमङ्गले। सतां मङ्गलदेवी सर्वेषां मङ्गलालये। पूज्या मङ्गलवारे च मङ्गलाभीष्टदैवते। पूज्ये मङ्गलभूपस्य मनवंशस्य सन्ततम्। मङ्गलाधिष्ठातृदेवी मङ्गलानां च मङ्गले। संसारमङ्गलाधारे मोक्षमङ्गलदायिनी। सारे च मङ्गलाधारे पारे त्वं सर्वकर्मणा। प्रतिमङ्गलवारे च पूज्ये त्वं मङ्गलप्रदे। स्तोत्रेणानेन शम्भुश्च स्तुत्वा मङ्गलचण्डिकां। प्रतिमङ्गलवारे च पूजां कृत्वा गतः शिवः। देव्याश्च मङ्गलस्तोत्रं यः शृणोति समाहितः। तन्मङ्गलं भवेत् शश्वन्न भवेत् तदमङ्गलम्। प्रथमे पूजिता देवी शम्भुना सर्वमङ्गला। द्वितीये पूजिता देवी मङ्गलेन ग्रहेण च। तृतीये पूजिता भद्रा मङ्गलेन नृपेण च।
चतुर्थे मङ्गले वारे सुन्दरीभिश्च पूजिता पञ्चमे मङ्गलाकाङ्क्षै नरैर्मङ्गलचण्डिका पूजिता प्रतिविश्वेषु विश्वेशैः पूजिता सदा ततः सर्वत्र सम्पूज्य सा बभूव सुरेश्वरी देवादिभिश्च मुनिभिर्मनुभिर्मानवैर्मुने देव्याश्च मङ्गलस्तोत्रं यो शृणोति समाहिता तन्मङ्गलं भवेत् ह्यश्वन्न भवेत् तन्मङ्गलम् वर्धन्ते तत्पुत्रपौत्रा मङ्गलं च दिने दिने इति श्री ब्रह्मवैवर्ते द्वितीये प्रकृतिखण्डे नारद नारायण संवादे मङ्गलोपाख्याने तत्स्तोत्रादिकथनं नाम चतुश्चत्वारिंशत्तमोऽध्यायः।